व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः। परधिः परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः। रामो विरामो विरतो मार्गो नेयो नयो नयः। वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः। हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः। ऋतुः सुदर्शनकारः परमेष्ठी परिग्रहः। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारस्थावरस्थाणुप्रमाणं बीजमव्ययम्। अर्थोऽनर्थो महाकोशो महाभोगो महाधनः। अनिर्विण्णस्थविष्ठो भूर्धर्मयूपो महामखः। नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः। यज्ञ युज्यो महेज्यश्च क्रतुः सत्रं सदां गतिः।